ॐ देवी सिद्धिदात्रे नमः। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिं नितम्बिनीं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहर्ति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिं नितम्बिनीं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहर्ति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहरति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहर्ति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहर्ति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहरति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते। सिद्धगन्धर्वयक्षार्दे रसुरेरमरेरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। या देवी सर्वभूतेषु मा सिद्धिदात्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितमनोरथार्थ चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदात्री यशस्विनीं स्वर्णवर्णा निर्वाणचक्र स्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदापद्मधरां सिद्धिदात्री भजेत। पाटम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनापल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां श्रीणकटिं निम्ननाभिनितम्बिनीं कञ्चनाभाशङ्खचक्र गदापद्मधरा मुकुटोज्ज्वलो स्मेरमुखी शिवपत्नी सिद्धिदात्री नमोऽस्तु ते। पाटम्बरपरिधानां नानालङ्कारभूषितां नलिस्थितां नलनाक्षिर्सिद्धिदात्री नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परम शक्ति परम भक्ति सिद्धिदात्री नमोऽस्तु ते। विश्वहरति विश्वप्रीता विश्ववार्चिता विश्वतीता सिद्धिदात्री नमोऽस्तु ते। भुक्तिमुक्तिकारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदायिनी सिद्धिदात्री नमोऽस्तु ते।